श्री अन्नपूर्णा अष्टोत्तरशतनामावली। ॐ अन्नपूर्णायै नमः। ॐ शिवायै नमः। ॐ देव्यै नमः। ॐ भीमायै नमः। ॐ पुष्ट्यै नमः। ॐ सरस्वत्यै नमः। ॐ सर्वज्ञायै नमः। ॐ पार्वत्यै नमः। ॐ दुर्गायै नमः। ॐ सर्वाण्यै नमः। ॐ शिववल्लभायै नमः। ॐ वेदवेद्यायै नमः। ॐ महाविद्यायै नमः। ॐ विद्यादात्र्यै नमः। ॐ विशारदायै नमः। ॐ कुमार्यै नमः। ॐ त्रिपुरायै नमः। ॐ लक्ष्म्यै नमः। ॐ भयहारिण्यै नमः। ॐ भवान्यै नमः। ॐ विष्णुजनन्यै नमः। ॐ ब्रह्मादिजनन्यै नमः। ॐ गणेशजनन्यै नमः। ॐ शक्त्यै नमः। ॐ कौमारजनन्यै नमः। ॐ शुभायै नमः। ॐ भोगप्रदायै नमः। ॐ भगवत्यै नमः। ॐ भक्ताभीष्टप्रदायिन्यै नमः। ॐ भवरोगहरायै नमः। ॐ भव्यायै नमः। ॐ शुभ्रायै नमः। ॐ परममङ्गलायै नमः। ॐ भान्यै नमः। ॐ चञ्चलायै नमः। ॐ गौर्यै नमः। ॐ चारुचन्द्रकलाधरायै नमः। ॐ विशालाक्ष्यै नमः। ॐ विश्वमात्रे नमः। ॐ विश्ववन्द्यायै नमः। ॐ विलासिन्यै नमः। ॐ आर्यायै नमः। ॐ कल्याणनिलयायै नमः। ॐ रुद्राण्यै नमः। ॐ कमलासनायै नमः। ॐ शुभप्रदायै नमः। ॐ शुभायै नमः। ॐ अनन्तायै नमः। ॐ मत्तपीनपयोधरायै नमः। ॐ अम्बायै नमः। ॐ संहारमधन्यै नमः। ॐ मृढान्यै नमः। ॐ सर्वमङ्गलायै नमः। ॐ विष्णुसेवितायै नमः। ॐ सिद्धायै नमः। ॐ ब्राह्मण्यै नमः। ॐ सुरसेवितायै नमः। ॐ परमानन्दायै नमः। ॐ शान्त्यै नमः। ॐ परमानन्दरूपिण्यै नमः। ॐ परमानन्दजनन्यै नमः। ॐ परानन्दप्रदायिन्यै नमः। ॐ परोपकारनिरतायै नमः। ॐ परमायै नमः। ॐ भक्तवत्सलायै नमः। ॐ पूर्णचन्द्राद्भुवदनायै नमः। ॐ पूर्णचन्द्रनिभांशुकायै नमः। ॐ शुभलक्षणसम्पन्नायै नमः। ॐ शुभानन्दगुणार्णवायै नमः। ॐ ॐ शुभसौभाग्यनिलयायै नमः। ॐ शुभदायै नमः। ॐ रतिप्रियायै नमः। ॐ चण्डिकायै नमः। ॐ चण्डमदनायै नमः। ॐ चण्डदर्पनिवारिण्यै नमः। ॐ मार्ताण्डनयनायै नमः। ॐ साध्व्यै नमः। ॐ चन्द्राग्निनयनायै नमः। ॐ सत्यै नमः। ॐ पुण्डरीकहरायै नमः। ॐ पूर्णायै नमः। ॐ पुण्यदायै नमः। ॐ पुण्यरूपिण्यै नमः। ॐ मायातीतायै नमः। ॐ श्रेष्ठमयायै नमः। ॐ श्रेष्ठधर्मात्मवन्दितायै नमः। ॐ असृष्ट्यै नमः। ॐ सङ्गरहितायै नमः। ॐ सृष्टिहेतुकवर्धिन्यै नमः। ॐ वृषारूढायै नमः। ॐ शूलहस्तायै नमः। ॐ स्थितिसंहारकारिण्यै नमः। ॐ मन्दस्मितायै नमः। ॐ स्कन्दमात्रे नमः। ॐ शुद्धचित्तायै नमः। ॐ मुनिस्तुत्यायै नमः। ॐ महाभगवत्यै नमः। ॐ दक्षायै नमः। ॐ दक्षाध्वरविनाशिन्यै नमः। ॐ सर्वार्थधात्र्यै नमः। ॐ सावित्र्यै नमः। ॐ सदाशिवकुटुम्बिन्यै नमः। ॐ नित्यसुन्दरसर्वाङ्ग्यै नमः। ॐ सच्चिदानन्दलक्षणायै नमः। ॐ सर्वदेवतासम्पूज्यायै नमः। ॐ शङ्करप्रियवल्लभायै नमः। ॐ सर्वधारायै नमः। ॐ महासाध्यै नमः। ॐ श्री अन्नपूर्णायै नमः।